सहनाववतु सहनौ भुनक्तु
सहवीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ अग्निमीळे पुरोहितं यज्ञस्य देवमृत्विजम् ओदारं रत्नधातमम् ॐ सनः पितेवसूनवे अग्ने सूपायनो भव स च स्वानः स्वस्तये ॐ स्वस्ति नो मिमीतामश्विना भवः स्वस्ति देव्यदितिरनर्वणः स्वस्ति पूषा सुरो दधातुनः स्वस्ति जावा पृथिवी सुचेतुना ॐ स्वस्तये वायुमुपब्रवामहे सोमं स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वगणं स्वस्तये स्वस्तय आदित्या सो भवन्तु नः ॐ विश्वे देवानो अद्य स्वस्तये वैश्वानरो वसुरग्ने स्वस्तये देवा अवन्तुर्भवः स्वस्तये स्वस्ति नो रुद्रः पाचं हसः ॐ स्वस्ति पित्रा वरुणा स्वस्ति पत्येति स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो अदिते कृते ॐ स्वस्ति पन्था मनुचरे मा सूर्या चन्द्रमसा विव पुनर्दतताघ्रता जानता सङ्गमे महि ॐ ये देवानां यज्ञिया यज्ञियाणां मनोर्यजग्रा मृगारुदज्ञाः तेनोरासन्दा मुरुगाय मज्य यूयं पात स्वस्तिभिः सदा नः ॐ येभ्यो माता वधुमद्भिन्वदेवयः पीयूषं द्यौ ललितिरग्निबर्हा